श्रीनारायण कवच राजोवाच यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवस्तनममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहेकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्टपरवसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदारहरेत्। ॐ हरिर्विदध्यान् मम शर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहो सुरयोथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवा तयशीर्षा मां पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तात् बलो गणात् क्रोधवशादेहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलिकिः कलेः कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया पात्रव्यात् गोविन्द आसङ्गममात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र एषः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत प्रयुक्तं दन्दग्ध्यरितनिमाशु कक्ष्यं यथावात सखो हुताशः गदेश निस्पर्श निवस्फलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजित प्रियासि कूष्माण्डवेनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कंपयन् त्वमतिग्मधारा शिवरारि सैन्य मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं चन्द्रछादै दुषामघोनां हरपाप चक्षुषां यन्नो भयं ग्रहेभ्योद्भूतकेभ्यो निभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात्
प्रियांतु संशयम सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपेण सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकम् विजयस्य संजसा येन दंशितो सूर्योतपान् एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वशात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया श्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथ स्त्रीर्भिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्य सविमानो यवाक्षिराः सबालकिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा चतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरा श्रीविष्णुकवच शान्ताकारं भुजगशयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्य वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथ ऊरो पातु त्रिविक्रमः गुह्यम पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठम कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठ जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजापयतकाले स्यात् परश्चाक्षरं परम् त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीहरिप्रार्थना स्तोत्रम् अतिमनोहरं सर्वसुन्दरं तिलकलक्षणं चञ्चलेक्षणं विबुधवन्दितं स्वामिनाथ ते वपुरिहासतो नो नित्यदर्शने मदनमोहनं प्रेममुदोहनं नयनगोचरं भक्तसञ्चरं भुवि सुदुर्लभं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने
निज जने सदा वांछितम हृदा परम सुखावहम हृत्तपोमहम परम मंगलम स्वामिनाथ ते वपुरिहास्तु नो नित्य दर्शने हृदय रोचनम बद्धमोचनम विगत शोचनम दीर्घलोचनम मृदुसितांबरम स्वामिनाथ ते वपुरिहास्तु नो नित्य दर्शने मधुर भाषणम पुष्पभूषणम विजित दूषणम शोक शोषणम प्रहसदाननम स्वामिनाथ ते वपुरिहास्तु नो नित्य दर्शने कुसुम शेखरम कोमलांतरम सदय दर्शनम दुःखकर्षणम विधिहरार्चितम स्वामिनाथ ते वपुरिहास्तु नो नित्य दर्शने परम पावनम लोक भावनम कुटिल कुंतलम पुष्प कुंडलम भव भयापहम स्वामिनाथ ते वपुरिहास्तु नो नित्य दर्शने सकल सिद्धिभिः सर्वत्र रिद्धिभिः श्रितपदम सदा योगिभिर्मुदा तदिदमेव हि विश्वामिनाथ ते वपुरिहास्तु नो नित्य दर्शने तव निवासतो दुर्गपत्तनम जयति भूतले सर्वतोधिकम भवदुपाश्रयात् मुक्तिरत्र यद वसति सर्वदान्यत्र दुर्लभा कुपत दुर्वनात् घोर यौवना रसन वृश्चिका लोभ लुब्धकात् बहुत्र तापदो भूरि संपदो मुहुरि हत्वया रक्षिता वयम् प्रबल संशयात् दुष्ट संश्रयान् मद विलेशयात् कुत्सिताशयात् स्मर सरीसृपान् मानमोपणान् मुनिपते वयं रक्षितास्त्वया अशुभ भावतः क्रोधावतो मृतिजनुर्भयात् पाप दुर्नयात् मधुमहाविषात् सर्वथामिषात् यतिवते वयं रक्षितात् स्वया विषयवारिधे स्तारिता तथा करुणया वयं भूरिशस्तथा तव पदाम्बुजा शक्ति विघ्नतः सततमेव नः पातुमर्हसि कवचनमासनं त्वदपदाम्बुजात् व्रजतु मान्यतो नाथ नः सदा इति वयं मुहुः प्रार्थयामहे निज जन प्रियं त्वामधीश्वर यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवस्तनममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहेकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् 12 विद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्ये शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतम् विद्या तेजस्तपो मूर्तिमिमं मन्त्रमुदार्हरेत् ॐ हरिर्विदध्यान् मम शर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वतविप्रवासी सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखलात् प्रमादान् नारायणः पातु नरश्चहासात् दत्तस्त्वयोगादथ योगनाथः पायाद् गुणेशः कपिलः कर्मबन्धात्
सनत कुमारो वतु कामदेवा तयशीर्षा मां पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तात् बलो गणात् क्रोधवशादिहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलिकिः कलेः कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया पात्रव्यात् गोविन्द आसङ्गममात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्रे एषः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत प्रयुक्तं दन्दग्ध्यरितनिमाशु कक्ष्यं यथा वात सखो हुताशः गदेश निस्पर्श निवस्फलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजित प्रियासि कूष्माण्डवेनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कंपयन् त्वमतिग्मधारा शिवरारि सैन्य मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं चन्द्रछादै द्विषामघो नाम हरपाप चक्षुषां यन्नो भयं गृहेभ्योद्भूतकेभ्यो निभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु संशयम सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपेण सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयस्य संजसा येन दंशितो सूर्योतपान् एतद्धार्यमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वशात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहो सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथ स्त्रीर्भिर्वृतो यत्र द्विजक्षयः गगनान्यापतत्सद्य सविमानो यवाक्षिराः सवालकिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात काले योधारयति चादृतः तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरा श्रीविष्णुकवच शान्ताकारं भुजगशयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्य वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं
सहार वक्षस्थल शोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ओम पूर्वतो मां हरिः पातो पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातो श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातो अधस्तात् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यम पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठम कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठ जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजापयत काले स्यात् परश्चाक्षरं परम् त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्री हरि प्रार्थना स्तोत्रम् अतिमनोहरं सर्वसुन्दरं तिलकलक्षणं चञ्चलेक्षणं विबुधवन्दितं स्वामिनाथ ते वपुरिहासतो नो नित्यदर्शने मदनमोहनं प्रेममुदोहनं नयनगोचरं भक्तसञ्चरं भुवि सुदुर्लभं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने निजजनैः सदा वाञ्छितं हृदा परम सुखावहं हृत्तपोमहं परममङ्गलं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने हृदयरोचनं बद्धमोचनं विगतशोचनं दीर्घलोचनं मृदुसिताम्बरं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने मधुरभाषणं पुष्पभूषणं विजितदूषणं शोकशोषणं प्रहसदाननं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने कुसुमशेखरं कोमलान्तरं सदय दर्शनं दुःखकर्षणं विधिहरार्चितं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने परम पावनं लोकभावनं कुटिलकुन्तलं पुष्पकुण्डलं भवभयापहं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने सकलसिद्धिभिः सर्वत्र रिद्धिभिः श्रितपदं सदा योगिभिर्मुदा तदिदमेव हि विश्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने तव निवासतो दुर्गपत्तनं जयति भूतले सर्वतोऽधिकं भवदुपाश्रयात् मुक्तिरत्र यद् वसति सर्वदान्यत्र दुर्लभा कुपत दुर्वनात् घोरयौवनात् रसनवृश्चिकात् लोभलुब्धकात् बहुत्र तापदो भूरि सम्पदो मुहुरिह त्वया रक्षिता वयं प्रबल संशयात् दुष्ट संश्रयान् मदभिलेशयात् कुत्सिताशयात् स्मर सरीसृपान् मानमोपणान् मुनिपते वयं रक्षितास्त्वया अशुभ भावतः क्रोधावतो मृतिजनुर्भयात् पापदुर्नयात् मधुमहाविषात् सर्वथामिषात् यतिवते वयं रक्षितात् स्वया विषयवारिधे स्तारिता तथा करुणया वयं भूरिशस्तथा तव पदाम्बुजा शक्ति विघ्नतः सततमेव नः पातुमर्हसि कवचनमासनं त्वदपदाम्बुजात् व्रजतु मान्यतो नाथ नः सदा इति वयं मुहुः प्रार्थयामहे निजजनप्रियं त्वामधीश्वर यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तनममाख्याहि वर्म नारायणात्मकम् यथा तथा यिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते
नारायणाख्यम वरमाह तदिहेकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्टपरवसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्येणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तम तत सर्वदिक्षो विनिर्दिशेत् आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदारहरेत् ॐ हरिर्विदध्यान मम शर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवा तयशीर्षा मां पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तात् बलो गणात् क्रोधवशादिहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलिकिः कलेः कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया पात्रव्यात् गोविन्द आसङ्गममात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रे एषः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत प्रयुक्तं दन्दग्ध्यरितनिमाशु कक्षं यथा वात सखो हुताशः गदेश निस्पर्श निवस्फलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजित प्रियासि कूष्माण्डवेनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारि सैन्य मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं चन्द्रछादै दुषामघोनां हरपाप चक्षुषां यन्नो भयं ग्रहेभ्योद्भूतकेभ्यो निभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु संशयमसद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नामो रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं
भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपेण सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयस्य संजसा येन दंशितो सूर्योतपान् एतद्धारयमाणस्तो यम यम पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वशात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहा दिव्यो व्याघ्रा दिव्यश्च करिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहो सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथ स्त्रीर्भिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्य सविमानो यवाक्षिराः सवालकिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात काले यो धारयति चाद्रितः तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतकृतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरा श्रीविष्णुकवच शान्ताकारं भुजगशयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्य वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यम पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठ जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजापयतकाले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीहरिप्रार्थनास्तोत्रम् अतिमनोहरं सर्वसुन्दरं तिलकलक्षणं चञ्चलेक्षणं विबुधवन्दितं स्वामिनाथ ते वपुरिहासतो नो नित्यदर्शने मदनमोहनं प्रेममुदोहनं नयनगोचरं भक्तसञ्चरं भुवि सुदुर्लभं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने निजजनैः सदा वाञ्छितं हृदा परम सुखावहं हृत्तपोमहं परम मंगलम स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने हृदय रोचनं बद्धमोचनं विगतशोचनं दीर्घलोचनं मृदुसिताम्बरम स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने मधुरभाषणं पुष्पभूषणं विजितदूषणं शोकशोषणं
प्रहसदाननम स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने कुसुमशेखरम कोमलान्तरम सदय दर्शनम दुःखकर्षणम विधिहरार्चितम स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने परम पावनम लोकभावनम कुटिलकुन्तलम पुष्पकुण्डलम भवभयापहम स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने सकल सिद्धिभिः सर्वत्र रिद्धिभिः श्रितपदं सदा योगिभिर्मुदा तदिदमेव हि विश्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने तव निवासतो दुर्गपत्तनम जयति भूतले सर्वतोऽधिकं भवदुपाश्रयात् मुक्तिरत्र यद् वसति सर्वदान्यत्र दुर्लभा कुपत दुर्वनात् घोरयौवना रसन वृश्चिका लोभलुब्धकात् बहुत्रतापदो भूरि संपदो मुहुरिह त्वया रक्षिता वयं प्रबल संशयात् दुष्ट संश्रयान् मद विलेशयात् कुत्सिताशयात् स्मर सरीसृपान् मानमोपणान् मुनिपते वयं रक्षितास्त्वया अशुभ भावतः क्रोधावतो मृतिजनुर्भयात् पाप दुर्नयात् मधुमहाविषात् सर्वथामिषात् यतिवते वयं रक्षितात् स्वया विषयवारिधे स्तारिता तथा करुणया वयं भूरिशस्तथा तव पदाम्बुजा शक्ति विघ्नतः सततमेव नः पातुमर्हसि कवचनमासनं त्वदपदाम्बुजात् व्रजतु मान्यतो नाथ नः सदा इति वयं मुहुः प्रार्थयामहे निज जन प्रियं त्वामधीश्वर यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तनममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधि श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहेकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेद्हृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदार्हरेत् ॐ हरिर्विदध्यान् मम शर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहो सुरयोथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवा धयशीर्षा मां पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तात् बलो गणात् क्रोधवशादिहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात्
कलिकिः कलेः कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया पात्रव्यात् गोविन्द आसङ्गममात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीत एको वतु पद्मनाभः श्रीवत्सधामा पररात्रे एषः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत प्रयुक्तं दन्दग्ध्यरितनिमाशु कक्ष्यं यथावात सखो हुताशः गदेश निस्पर्श निवस्फलिंगे निस्पिंढि निस्पिंढ्यजित प्रियासी कूष्माण्डवेनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कंपयन् त्वमतिग्मधारा शिवरारि सैन्य मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं चन्द्रछादै दुषामघोनां हरपाप चक्षुषां यन्नो भयं ग्रहेभ्योद्भूतकेभ्यो निभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु संशयम सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नामो रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपेण सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकम् विजयस्य संजसा येन दंशितो सूर्योतपान् एतद्धार्यमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वशात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च करिहिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया श्वाङ्गं जहौ सौमरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथ स्त्रीर्भिर्वृतो यत्र द्विजक्षयः गगनान्यापतत्सद्य सविमानो यवाक्षिराः सबालकिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात काले योधारयति चाद्रितः तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरा श्रीविष्णुकवच शान्ताकारं भुजगशयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्य वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्तात् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथ ऊरो पातु त्रिविक्रमः
गुह्यम पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठम कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठ जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजापयतकाले स्यात् परश्चाक्षरं परम् त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्री हरि प्रार्थना स्तोत्रम् अतिमनोहरं सर्वसुन्दरं तिलकलक्षणं चञ्चलेक्षणं विबुधवन्दितं स्वामिनाथ ते वपुरिहासतो नो नित्यदर्शने मदनमोहनं प्रेममुदोहनं नयनगोचरं भक्तसञ्चरं भुवि सुदुर्लभं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने निजजनैः सदा वाञ्छितं हृदा परम सुखावहं हृत्तपोमहं परममङ्गलं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने हृदयरोचनं बद्धमोचनं विगतशोचनं दीर्घलोचनं मृदुसिताम्बरं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने मधुरभाषणं पुष्पभूषणं विजितदूषणं शोकशोषणं प्रहसदाननं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने कुसुमशेखरं कोमलान्तरं सदय दर्शनं दुःखकर्षणं विधिहरार्चितं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने परम पावनं लोकभावनं कुटिलकुन्तलं पुष्पकुण्डलं भवभयापहं स्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने सकलसिद्धिभिः सर्वत्र रिद्धिभिः श्रितपदं सदा योगिभिर्मुदा तदिदमेव हि विश्वामिनाथ ते वपुरिहास्तु नो नित्यदर्शने तव निवासतो दुर्गपत्तनं जयति भूतले सर्वतोऽधिकं भवदुपाश्रयात् मुक्तिरत्र यद् वसति सर्वदान्यत्र दुर्लभा कुपत दुर्वनात् घोरयौवना रसनवृश्चिका लोभलुब्धकात् बहुत्र तापदो भूरि सम्पदो मुहुरिह त्वया रक्षिता वयं प्रबल संशयात् दुष्ट संश्रयान् मदभिलेशयात् कुत्सिताशयात् स्मर सरीसृपान् मानमोपणान् मुनिपते वयं रक्षितास्त्वया अशुभ भावतः क्रोधावतो मृतिजनुर्भयात् पापदुर्नयात् मधुमहाविषात् सर्वथामिषात् यतिवते वयं रक्षितात् स्वया विषयवारिधे स्तारिता तथा करुणया वयं भूरिशस्तथा तव पदाम्बुजा शक्ति विघ्नतः सततमेव नः पातुमर्हसि कवचनमासनं त्वदपदाम्बुजात् व्रजतु मान्यतो नाथ नः सदा इति वयं मुहुः प्रार्थयामहे निजजनप्रियं त्वामधीश्वर।